नारायणा अखिलगुरो भगवन्नमस्ते नारायणीय दशकम् क्रमेण सर्गे परिवर्तमाने कदा विदिव्याहासनकादयस्ते भवद्विलोकाय विकुण्डलोकम् प्रपेदिरेमारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमं तं भवतो निकेतम् मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृच्छून् भवनं विवृक्षून् ध्वास्थौ जयस्तान्विजयोऽप्यरुन्धाम् ते तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्डलोकानुचितप्रचेष्टौ कष्टौ युवाम् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्तिने मधुस्तान् तदेतदाज्ञाय भवानवाप्तः सखैव लक्ष्म्या बुजाच्च गहेश्वराम् सार्पिदचारुबाहुः आनन्दयम् तानभिराममूर्त्या प्रसाद्य गीर्भिः स्तुवदौ मुनीन्द्रान् अनन्यनादवद पार्षदौ तौ संरम्भयोगेन उपेदमित्यादकृपम् न्यगादीः द्दीयवृत्त्यावदकाश्यपाथौ सुरारिवीरा उदिदौ दिदौतौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाण्यौ हिरण्यपूर्वः परो हिरण्याच इति प्रदीतक उभौ भवन्नादमशेषलोकम् रुषान्यरुद्धाम् निजवासनान्धौ तयोर्हिरण्याच महासुरेन्द्रो रणा यदा वन्दनवाप्तवैरी भवत्प्रियाष्माम् सलिले निमज्ज्य चचारि गर्वाधिनदन् गदावान् ततो जलेशात् सदृशम् भवन्धं निशम्य बभ्रामगवेषयस्त्वाम् भक्तदृश्यः सकृपानि ते त्वम् निरुन्दिरोकान् मरुदालयेशः नारायणो अखिलगुरो भगवन्नमस्ते हरे कृष्णा गुरुवायुरप्पा नारायण नारायण नारायण